ॐ श्रीञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च भगश्च मे द्रविणञ्च मे यन्ता च मे धत्ता च मे क्षेमश्च मे धृतिश्च विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे तयश्च मरुतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयश्च जीवातुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुतञ्च मे शयनञ्च मे सूषात् सुदिनञ्च मे ॐ शान्ति शान्ति शान्तिः अन्यव उतोत इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः यात इषः शिवतमा शिवं बभूवते धनुः शिवा शरव्या यातवतया नो रुद्रमुडया याते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवा शन्तमया गिरिशन्ताभिजागशीः रामिषुं गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रतां कुरु माहिगुंसेः पुरुषं जगते शिवेन वचसा त्वा गिरिसाक्षावदामसि यथा नः सर्वमिज्जगदयक्ष्मकं सुमना असत् ध्यवोचदधिभक्ता प्रथमो दैव्योऽभिषक् अहीगुश्च सर्वान् जम्भयन् सर्वाच्चयातु धान्यान् असौ यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः ये चेमागुं रुद्रा अभितो धिक्षुश्रिताः सहस्रशो शागुंहेड ईमहे असव्यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः उतैनं विश्वा भूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीदृशे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः धन्वनस्त्वमुभयोरार्त्नियोज्याम् याश्च देहस्त इषवः पराता भगवो वपा अवतत्यथनुस्त्वगुं सहस्राक्षशते शुधे निशीर्यशल्यानां मुखा शिवो नः सुमना भवा विज्यन्थनः कपर्दिनो विशल्यो बाणवागुं उता अनेशन्नस्येषव आभुरस्य निषङ्गतिः याते हेतिर्मे धृष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधाय नातताय धृष्णवे त्वाभ्यामुतते बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अधो य इषुधिस्तवारे अस्मिन्निधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निरुद्राय नीलकण्ठाय मृत्युञ्जय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै पतये नमो नमो रुद्राय तथाविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिज्य कक्षाणां पतये नमो नमो भुवन्तये वारिवस्तुताय औषधीनां पतये चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवेताय धावते सत्त्वनां पतये नमः नमः सहमानायुनि व्याधिनीनां पतये नमो नमः कटुभाय शङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते
स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सृगाविभ्यो जिघागुंसभ्यो पुष्णदा पतये नमो नमो सिमभ्यो तञ्चरभ्यः प्रकृन्तानां पतये नमो नमः उष्णीषिणे गिरिचर कुरुञ्चानां पतये नमो नमः इषुमद्भ्यो धन्वाविभ्यश्च वो नमो आतन्वानेभ्यः प्रचितधानेभ्यश्च वो नमो आयश्चभ्यो विदृजभ्यश्च वो नमो नमो स्यभ्यो विद्यभ्यश्च वो नमो नमः आशीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः व्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्त्रिगुंहतेभ्यश्च वो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमः तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलाले कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो इषुकृभ्यो धन्वकृभ्यश्च वो नमो नमो मृगयुभ्यश्वनिभ्यश्च वो नमो श्वभ्यश्वपदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठ नमः कपर्दिने च व्युप्तकेशाय च नमः सहस्राक्ष शतधन्वने च नमो गिरिशाय च चिरविष्टाय च नमो मेढष्टमाय चेषु नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धा नमो अग्र्याय च प्रथमाय च नमः आशवे च गिराय च नमः शीघ्र्याय च नमः ऊर्व्याय च वस्वन्याय च नमः श्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च नमो जघन्याय च बुद्ध्याय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम नम उर्वर्याय च खल्याय च नमः श्लोक्याय च अवसान्याय च नमो वन्याय च कक्ष्या नमः श्रवाय च प्रतिश्रवाय च नमः आसुषेणाय च नमः शूराय च वभिन्दते च नमो वर्मिणे च वरूधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च नमो निषङ्गिणे चेषु धिमते च नमस्तेक्ष्णे च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च नमो वर्ष्याय च नमो मेघ्याय च विद्युत् नमः ईद्रियाय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे हनीयसे च नमो वृक्षेभ्यो हरिकेशे नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तर नमः आचार्याय च लाद्याय च नमः षष्ठ्याय च फेन्याय नमः श्रीगत्याय च प्रभात्याय च
नमः हिरण्याय च प्रपथ्याय च नमः किगुंशिराय च क्षयणाय नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च कृत्याय नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः सुष्ट्याय च हरित्याय च नमो लोप्याय लप्याय च नमः ऊर्जाय च शूर्याय च नमः पर्ण्याय च पर्णसद्याय च नमो पुरमाणाय चाभिघ्नते च नमः प्रक्षिदते च नमो वक्किरिकेभ्यो देवानानुहृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्तेभ्यो नमः निर्हतेभ्यो नमः वत्तेभ्यः अन्धदत्पदे दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां माभेर्मा रोमो येषां किञ्चनाममत् या ते रुद्रशिवा तनोः शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागुं रुद्राय तपसे कवर्जिने क्षयद्वीराय प्रभरामहे मतिम् यथा नश्यमशद्विपदे चतुष्पदे विश्वं पुष्ट ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनो मयस्त्वधिक्षयद्वीराय नमसा विधेमते यच्छञ्चयाश्च मनुरायजे पिता तदस्यामतव रुद्रप्रणीतौ मानो महान्तमुतमानो अद्भुतं मान उक्षन्तमुतमान उक्षितम् मानो वदेः पितरं मोतमातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतनये मान आयुषिमानो गोषुमानो अश्वेषुरीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते आरात्ते गोघ्न उत पूरुषघ्ने क्षयद्वीराय सुम्नमस्मेते अस्तु छाजनो अधिच देव ब्रोत्यधाजनः शर्म यच्छद्विपर्वः स्तुहि श्रुतङ्गर्तसदञ्जुवानं मृगन्न भीमं वहतृमुग्रम् मृडाचरित्रे रुद्रस्तव अन्यन्ते अस्मन्निवपन्तु सेनाः परिणो रुद्रस्य हेतुर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरा मघवद्भ्यस्तनुष्वमेध्वस्तोकायतनयाय मृडया मेढुष्टमशिवतमशिवो नः सुमना भव हरमे वृक्ष आयुधं निधाय कृत्यं वसान आचरपिनाकं बिभ्रदागैः विकिरितविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोऽन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृति सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याम् एषागुं सहस्रयोजने वसन्वानि तन्मसि अस्तुन्महत्यर्नवेऽन्तरिक्षे भवा अधि नीलग्रीवाश्चिदिगण्ठाः सर्वा अधः क्षमाचराः नीलग्रीवाश्चिदिगण्ठा दिवगुं रुद्रा उपश्रिताः वृक्षेषु सस्पेञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखाशः कपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथां पथि रक्षय ऐलवृथा यव्युधः ये तीर्थानि प्रचरन्ति श्रुतावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्राविदस्थिरे येषागुं सहस्रयोजने वसन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिवि ये अन्नं वातो वर्षमिषवस्तेभ्यो दश दक्षिणा दश प्रदीचे दशोदीचेर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु ते यं विष्णु तिश्च नो द्वेष्टिरं भोजं भेद त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्
यो रुद्रो अग्नौ यो अप्सु य ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमुष्टहयत्सुधन्वायो विश्वस्य क्षयति भेषजस्य यक्ष्वामहेशो मनसाय रुद्रन्नमोभिर्देवमसुरन्दुरस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवाभिवर्षिणः एते सहस्रमयुतं पाशामृत्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणाङ्ग्रन्थिरशिरुद्रो महाविशान्तकः तेनान्येनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि शान्ति शान्ति शान्तिः अग्ना विष्णो सजोषसे मा वर्धन्तु वाङ्गिरः द्युम्नैर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रियतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे चित्तञ्च म आधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रं दक्षश्च मे बलञ्च म ओजश्च मे सहश्च म आयुश्च मे जरा च म आत्मा तनोश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च परोगंसि च मे शरीराणि च मे ज्येष्ठ्यं च म आधिपत्यं च मे मन्युश्च मे भावश्च मे मश्च मे अम्भश्च जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च वर्ष्मा च मे द्राघुया च मे वृद्धं च मे वृद्धिश्च सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशिश्च मे प्रियश्च मे क्रीडा च मे मोदश्च मे जातं च जनिष्यमाणं च मे सोक्तं च मे सुकृतं च वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च सुपथं च मरुद्धं च मरुद्धिश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च क्षीरं च मे लयश्च मरुतं च मे मृतं च मे यक्ष्मं च मे नाम जीवादुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सोषा च मे सुदिनं च मे ऊर्च मे सुहृदा च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सिद्धिश्च शपेदिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रं औद्भिद्यं च मे रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे प्रभुज मे बहुज मे भूयश्च मे पूर्णतरं च मे क्षुतिश्च मे कूयवाश्च मेऽन्नं च मे क्षुश्च मे प्रेहयश्च मे जवाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे अश्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे शिखराश्च मे वनस्पतिश्च हिरण्यं च मे यश्च मे शीशं च मे त्रपुश्च मे श्यामं च मे लोहं च मे आपश्च मे विरुधश्च म औषधयश्च कृष्टभत्यं च मे ग्राम्याश्च मे पशवारण्याश्च विज्ञेन कल्पन्तां वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्धश्च मे विधिश्च मे गतिश्च मे
अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च धाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे अश्विनो च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च द्यौश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे अगुंसश्च मे रश्मिश्च मे दाभ्यश्च मेऽधिपतिश्च म उपागुंसश्च मे अन्तर्यामश्च ऐन्द्रवायवश्च मे मैत्रावरुणश्च आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थीच आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च वैश्वानरश्च मरुद्ग्रहाश्च मे दिग्राह्याश्च ऐन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च माहेन्द्रश्च मादित्यश्च मे सावित्रश्च मे सारस्वतश्च पौष्णश्च मे वात्नीवतश्च मे हार्योजनश्च मे विद्मश्च वरेश्च मे वेदिश्च मे धिष्णियाश्च मे सुजश्च मे जमजाश्च मे ग्रावाणश्च मे श्वरवश्च म उपरवाश्च मे धिजवने च मे द्रोणकलशश्च मे वायव्यानि च मे भूतभृच्च म आधवनीयश्च म आग्ने हविर्धानं च मे ग्रहाश्च मे सदश्च मे पुरोडाशाश्च मे पजिताश्च मे बभृतश्च मे स्वगाकारश्च मे अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे अश्वमेधश्च मे पृथिवी च मे दिदिश्च मे दिदिश्च मे द्यौश्च मे शक्वरीरङ्गुलज्योतिषश्च यज्ञेन कल्पन्तामृच्च मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च अदश्च मे व्रतं च मे होरात्रयोर्वृष्ट्या बृहद्रथन्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्रयविश्च मे त्रयवी च मे जित्यवाच्च मे जित्यवी पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्यौही च पष्टवाच्च मे पष्टौही च उक्षा च मे वशा च मर्यभश्च मे वेहश्च मे नड्वान् धेनुश्च म आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पताम् ज्ञानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पताम् श्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाग्यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् एका च मे त्रिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशश्च मे त्रयस्त्रिंशश्च मे चतुस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे षट्त्रिंशश्च मे चत्वारिंशश्च मे चतुश्चत्वारिंशश्च मे अष्टाचत्वारिंशश्च मे भाजश्च प्रथमश्चाभिरश्च क्रतुश्च व्यष्णियश्चान्द्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च इडादेवहोर्मनुर्यज्ञने बृहस्पतिरुक्थामदा सगुंषि सद्विश्वे देवाः सूक्तवाचः पृथिवीमात् मामाहिगुंषेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्या मधुमतीं देवेभ्यो वाचमुद्यासु शुश्रूषेण्यां मनुष्येभ्यस्तन्मा देवा शोभायै पितरोऽनुमदन्तु। ॐ शान्ति शान्ति शान्ति।